तस्मै यता यता चिदात्मकं पुरुषाय बीजाय परिष्यापि धीमहि यस्मिन् इदं यताश्चेतं त्यनेदं यः इदं स्वयं यस्मत् प्रश्याम च परस्थं प्रपद्ये स्वयंभुवम् ये स्वत्मनीदम् తాకట్టులో ఉన్న బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకే మేము కొంటాం శర్మ గోల్డ్ కంపెనీ నిజమాయావ అర్పితం క్వచిత్ విభాతం క్వచిత్ తత్తిరోత్థితం అవిత్తాదృక్ సాక్షయుభ్యం తదీక్షస్తయా आत्मा मूलो अवतु मां प्रपर्ते कालेन पञ्चत्वमेतेषु कृत्सानसौ लोकेषु फलेषु च सर्वहेतु तमस्तथा असित्कहनं गभीरं यस्तस्य परेऽपि विर्जाति विभु यस्य देवा ऋषया पदं विदुचन्तु पुन को अरहति कन्तु मिरीतुं यदा न तस्य अकुरीतिभिचष्टातो दुर्द्या अनुक्रमसामर्पातु यदा त्रिक्षोषवायस्य पदं सुमङ्गलं विमुक्त संगा मुनयसु साधवा चरन्त्य लोकावृतमवारणं वने भूतानां भूताश्रित्सामेकतीः न विद्याते यस्य चाजन्म कर्म वा नानामरूपे गुणदोषायमेव तदापि लोकाव्ययः सम्भव्यय सम्माव्यय तन्युन्कालमृच्छन्ति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्ताय अरूप्यो रूपाय नम आश्चार्यकर्मणि नामात्मप्रदीपाय साक्षिणि परमात्मनि नमो गिरां विदुराय मनसाक्षेस्तामपि नामात्मा प्रदीपाय साक्षिणि परमात्मनि गिरां विदुरूप्या मनसाक्षेस्तम् अपि सात्वेन प्रतिलभायै नैष्कर्मयेन विपश्चिताः नमा कैवल्यानदया निर्वाणशोकसंविदेः सात्वेन प्रतिलभयाय नैष्कर्मयेन विपश्चितेः नमा कैवल्यानदया निर्वाणसुखसंविदेः नम संताय घोराय मुदाय गुणधर्मिने निर्विशेषाय संज्ञाय नमो ज्ञानगणयश्च नमस्थानाय घोराय मुदाय गुणधर्मिने निर्विशेषाय संज्ञाय नमो ज्ञानगणयश्च क्षेत्रगणाय नमस्तुभ्यं सर्वत्याक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृत्यै नमः क्षेत्रज्ञाय नमस्तुभ्यं सर्वध्यक्षसाक्षिणे पुरुषायात्ममूलाय मूलप्रकृताय नमः सर्वेन्द्रिये गुणदृष्टे सर्वप्रत्याय हेतवे हस्ताच्छया युक्ताय सदा वसाय ते नमः
त्वया गुणदृष्टे सर्वप्रत्यायहेतवे असाता च या युक्ताय सदा वसाय ते नमः नमो नमस्ते अखिलाकारण्याय निशकरणाय अभूतकारणाय सर्वागमनाय महर्वाय नमो अपर्वकाय परनाय नमो नमस्ते अखिलाकारणाय निष्करणाय अद्भुतकरणाय सर्वगमामानया महावाय नमो अपर्वाकय परयान्यये गुणरणीचश्चिदोक्षमाय पाय तत्क्षोपविप्रूजति मनसाय नैष्कर्म्याभावेन विवर्जितागम स्वयं पराक्षय नमस्करोमि गुणरानिश्चनाचिद्मूषणपाय तक्षोपविपुश्चितमनसाय नैष्कर्म्याभावेन विवर्जितागम स्वयं पराक्षय नमस्करोमि मद्रुप्रपन्ना पशुपशु विमोक्षनाय मुक्ताय भूरिकारुण्याय नमो नाय स्वांसेन सर्वतनुबृण्मनसि प्राप्तीत प्रज्ञां दृशे भगवते बृहते नमस्ते मातृप्रपन्ना पशुपसा विमोक्षनाय मुक्ताय भूरिकारुण्य नमो अनयाय स्वांसेन सर्वातनुबृण्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मा आत्मजाप्तगृहवितजनेषु सत्ते दुष्प्रपन्याय गुणसङ्गविवर्जिताय नुक्तां विश्वहृदाय परिभविताय जनात्मने भगवते नमो ईश्वराय आत्मा आत्मजाप्तगृहावितजनेषु साक्तै दुष्प्रपन्नाय गुणसङ्घविवर्जिताय नुक्तां विसहृदाय परिभविताय जन्मात्मने भगवते नमो ईश्वराय यं धर्मकाम अर्थविमुक्तिकाम भजने तु इष्टं गतिमपुप्नावति किं त्वदीस्तो रत्यापि देहमव्ययं करोतु मे अदिहृदयायो विमोक्षणम् यं धर्माकम् अर्थविमुक्तिकाम भजन्त इष्टं गतिमाप्नुवन्ति किं त्वदासीशोरत्ययपि देहमव्ययं करोतु मे अधिभृन्द्यविमोक्षणम् यकन्ति नो यस्य नाकचन् धर्मवश्चन्ति ये वै भगवत्प्रपन्नाः अत्याभूतं तचिच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमाश्रकं ब्रह्मपरं परेशम् अव्यक्तं मध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवन्ति दूरम् अनन्तमद्यं परिपूर्णमीडे यस्य ब्रह्मादय देवलोकशरच्चन्द्रनामरूपविवीदीन पल्कव्यचाकलया कृता
यदार्चिषो अग्ने सवितुर्गभं वाष्टिजे लीर्वन्ति संयन्त्य साकृत्स्वरिष्टो तन्दायत्ययं गुणसंप्रवाह बुद्धिर्मनकानि शरीरसर्गा सवैन देवा असुरमर्त्यात्रियं नास्त्री नाशन्दो नापुनं नाजन्तु नायं गुणकर्मनासनच्चरश्चन्द्रनिषेधशेषो चयत्ता अशेषाः जीजीविषेनाहमिहामुय किम् अन्तर्बाहिश्च वर्ता ये भयोन्याः इच्छामि कलेन यस्या विप्लवतस्य आत्मलोकवरण्यस्य मोक्षम् योगरन्दितकर्मणो हृदि योगविभति योग्निनोऽयं प्रपश्यन्ति योगश्यान्तं नतोऽस्म्यहम् नमो नमस्तुभ्यम् असयस्य वेदाशक्तितरयाय अखिलन्दिगुणयाः प्रपन्नापदया द्रुहन्ता शक्तय खदित्रियं नयं वप्यवात्मने नयं वेदास्वमान्तमनं यश्च यक्तः विद्यहस्तम् तं द्रुरायन्ति महत्यमं भगवन्तमितो अश्मयहम् विभातं क्वचित्तत्तिरोत्थितम् अविद्धादृक्साक्षयुभ्यं तदीक्षस्तयः आत्मा मूलो अवतु मां प्रपर्ते कालेन पञ्चत्वमेतेषु कृत्सानसौ लोकेषु बलेषु च सर्वहेतु तमस्तथा असिद्गहनं गभीरं यस्तस्य परेऽपि विर्जाति विभो नायस्य देवा ऋषया पदं विदुचन्तु पुनः कोऽर्हति गन्तुमीरितुं यदा न तस्य अकुरीतिभिविचष्टातो दुर्द्या अनुक्रमसामर्पातु यदा दृक्षोशवायस्या पदं सुमङ्गलं विमुक्त सङ्गामुनयसु साधवा चरन्त्यलोकावृतमवारणं वनि भूतनां भूताश्रित्सामे गतिः न विद्याते यस्य चाजन्म कर्म वा नानामरूपे गुणदोषाय वेव तदापि लोकाव्ययः सम्भव्यय सम्माव्यया तन्युन्कालमृच्छन्ति
तस्मै नमः परेशाय ब्रह्मणे अनंतशक्ताय अरूप्यो रूपाय नमः आश्चार्यकर्मणे नामात्म प्रतीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसाक्षेस्तामपि नमात्मा प्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुरूप्य मनसाक्षेस्तम् अपि सात्वेना प्रतिलभायै नैष्कर्मयेन विपश्चिताः नमा कैवल्यान दया निर्वाण शोख संविदे सात्वेन प्रतिलभयाय नैष्कर्मेयेन विपश्चिते नमा कैवल्यान दया निर्वाण शोख संविदे नम संताय घोराय मुदाय गुणधर्मिने निर्विशेषाय संज्ञाय नमो ज्ञानगणयश्च नमस्तानाय घोराय मुदाय गुणधर्मिने निर्विशेषाय संज्ञाय नमो ज्ञानगणयश्च क्षेत्रगणाय नमस्तुभ्यं सर्वत्याक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृत्यै नमः क्षेत्रज्ञाय नमस्तुभ्यं सर्वत्यक्षसाक्षिणे पुरुषायात्ममूलाय मूलप्रकृताय नमः सर्वेन्द्रिये गुणदृष्टे सर्वप्रत्याय हेतवे हस्ताक्षया युक्ताय सदा वसाय ते नमः सर्वेन्द्रया गुणदृष्टे सर्वप्रत्याय हेतवे असाताक्षया युक्ताय सदा वसाय ते नमः नमो नमस्ते अखिलाकारण्याय निशकरणाय अभूतकारणाय सर्वागमनाय महर्वाय नमो अपर्वगाय परणाय नमो नमस्ते अखिलाकारणाय निष्करणाय अद्भुतकरणाय सर्वगमामानयामहवाय नमो अपर्वागय परयान्यये गुणर्रणीचश्च चिदोक्षमाय पाय तत्क्षोभ विप्रूजति मनसाय नैष्कर्म्याभावेन विवर्जितागम स्वयं पराक्षय नमस्करोमि गुणरानिश्चनाचिद्मूषन पाय तक्षोभ विपुश्चित मनसाय नैष्कर्म्याभावेन विवर्जितागम स्वयं पराक्षय नमस्करोमि मद्रुप्रपन्ना पशुपशु विमोक्षनाय मुक्ताय भूरिकारुण्याय नमो अनाय स्वांसेन सर्वतनुबृण्मनसि प्राप्तीत प्रज्ञां दृशे भगवते बृहते नमस्ते मातृप्रपन्ना पशुपसा विमोक्षनाय मुक्ताय भूरिकारुण्य नमो अनयाय स्वांसेन सर्वातनुबृण्मनसि प्रतीथ प्रत्यदृशे भगवते बृहते नमस्ते
आत्मा आत्मजाप्त गृह वितजनेषु सत्ते दुष्प्रपन्याय गुणसंग विवर्जितायाः नुक्तां भीष्महृदाय परिभविताय जनात्मने भगवते नमो ईश्वराय आत्मा आत्मजाप्त गृहावित जनेषु साक्ते दुष्प्रपन्नाय गुणसंघ विवर्जिताय नुक्तां भीष्महृदाय परिभविताय जन्मात्मने भगवते नमो ईश्वराय यं धर्म काम अर्थ विमुक्ति काम भजने तु इष्टं गतिमपुप्नावति किं त्वदीस्तो रत्यापि देहमव्ययं करोतु मे अदेहृदयायो विमोक्षणम् यं धर्माकं अर्थ विमुक्ति काम भजन्त इष्टं गतिमाप्नुवन्ति किं त्वदासीशो रत्ययपि देहमव्ययं करोतु मे अधिभृन्द्य विमोक्षणम् यकन्ति नो यस्य नाकचन् धर्मवश्चन्ति ये वै भगवत्प्रपन्नाः अत्याभूतं तचिच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमाशकं ब्रह्मपरं परेशं अव्यक्तं मध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवन्ति दूरम् अनन्तमत्यं परिपूर्णमीडे यस्य ब्रह्मादय देवलोकशरच्चन्द्रनामरूपविभीदीन पल्कव्यचाकलया कृताः यदार्चिषो अग्निसवितूर्गभं वाष्टिजे निर्वन्ति संयन्त्य साकृत्स्वरिष्टो दायत्ययं गुणसंप्रवाह बुद्धिर्मनकानि शरीरसर्गाः स वै न देवा असुरमर्त्यात्रियं नास्त्री नाशन्दो नापुनं नाजन्तु नायं गुणकर्मनासनच्चरश्चन्द्रनिषेधशेषो च यत्ता अशेषाः जी जी विशेनाहमिहामुय किम् अन्तर्बाहिश्च वर्ताये भयोन्याः इच्छामि कलेन यस्या विप्लवतस्य आत्मलोकवरण्यस्य मोक्षम् योगरन्दितकर्मणो हृदि योगविभति योग्निनोऽयं प्रपश्यन्ति योगशान्तं नतोऽस्म्यहम् नमो नमस्तुभ्यम् असयस्य वेदाशक्तितरयाय अखिलन्दिगुणयाः प्रपन्ना परया द्रुहन्ता शक्तय खदीत्रियं नयं वप्यवात्मने नयं वेदास्वमान्तमनं यश्च यक्तः विद्यहस्तं तं द्रुरायन्ति महत्यमं भगवन्तमितो अश्मयहम्
तस्मै यता यता चिदात्मकं पुरुषाय यदि बीजाय परिष्यापि धीमहि यस्मिन् इदं यताश्चेतं त्यनेदं यः इदं स्वयं यस्मत् प्रश्याम च परस्थं प्रपद्ये स्वयं भुवम् ये स्वत्मनीदं निजमायाव अर्पितं क्वचित् विभातं क्वचित् तत्तिरोत्थितम् अविद्धादृक् साक्षयुभ्यं तदीक्षस्तयः आत्मा मूलो अवतु मां प्रपर्ते कालेन पञ्चत्वमेतेषु कृत्सानसौ लोकेषु बलेषु च सर्वहेतु तमस्तथा असिद्गहनं गभीरं यस्तस्य परेऽपि विर्जाति विभु नायस्य देवा ऋषया पदं विदूचन्तु पुनः को अर्हति गन्तुमीरितुं यदा न तस्य अकुरीतिभिचष्टातो दुर्द्या अनुक्रमसामर्पातु यदा त्रिक्षोषवायस्या पदं सुमङ्गलं विमुक्त सङ्गा मुनयसु साधवा चरन्त्यलोकावृतमवारणं वने भूतनां भूताश्रित्सामेकतीः न विद्यते यस्य चाजन्म कर्म वा नानामरूपे गुणदोषाय वेव तदापि लोकाव्ययः सम्भव्यय सम्माव्यय तन्युन्कालमृच्छन्ति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्ताय अरूप्यो रूपाय नम आश्चार्यकर्मणि नामात्मप्रदीपाय साक्षिणि परमात्मनि नमो गिरां विदुराय मनसाक्षेस्तामपि नामात्मा प्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुरूप्य मनसाक्षेस्तम् अपि सात्वेन प्रतिलभायै नैष्कर्मयेन विपश्चिताः नमा कैवल्यानदया निर्वाणशोकसंविदेः सात्वेन प्रतिलभयाय नैष्कर्मेयेन विपश्चितेः नमा कैवल्यानदया निर्वाणशोकसंविदेः नम संताय घोराय मुदाय गुणधर्मिने निर्विशेषाय संज्ञाय नमो ज्ञानघनयश्च नमस्तानाय घोराय मुदाय गुणधर्मिने निर्विशेषाय संज्ञाय नमो ज्ञानघनयश्च क्षेत्रगणाय नमस्तुभ्यं सर्वत्याक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृत्यै नमः क्षेत्रज्ञाय नमस्तुभ्यं सर्वत्यक्षसाक्षिणे पुरुषायात्ममूलाय मूलप्रकृताय नमः सर्वेन्द्रिये गुणदृष्टे सर्वप्रत्याय हेतवे हस्ताच्छया युक्ताय सदा वसाय ते नमः
सर्वेन्द्रय गुणदृष्टे सर्वप्रत्याय हेतवे असाता च या युक्ताय सदा वसाय ते नमः। नमो नमस्ते अखिलाकारण्याय निशकरणाय अभूतकारणाय सर्वागमनाय महर्वाय नमो अपर्वगाय परनाय। नमो नमस्ते अखिलाकारणाय निष्करणाय अद्भुतकरणाय सर्वगमामानया महावाय नमो अपर्वागय परयान्यये। गुणर्रणीचश्च चिदोक्षमाय पाय तत्क्षोप विप्रूजति मनसाय नैष्कर्म्याभावेन विवर्जितागम स्वयं पराक्षय नमस्करोमि। गुणरानिश्चनाचिद्मूषन पाय तक्षोप विपुश्चित मनसाय नैष्कर्म्याभावेन विवर्जितागम स्वयं पराक्षय नमस्करोमि। मद्रुप्रपन्ना पशुपशु विमोक्षनाय मुक्ताय भूरिकारुण्याय नमो नाय। स्वांसेन सर्वतनु बृण्मनसि प्राप्तीत प्रज्ञां दृशे भगवते बृहते नमस्ते। मातृप्रपन्ना पशुपसा विमोक्षनाय मुक्ताय भूरिकारुण्य नमो अनयाय। स्वांसेन सर्वातनु बृण्मनसि प्रतीथ प्रत्यदृशे भगवते बृहते नमस्ते। आत्मा आत्मजाप्त गृह वित जनेषु सत्ते दुष्प्रपन्याय गुणसंग विवर्जिताय नुक्तां विस्वहृदाय परिभविताय जनात्मने भगवते नमो ईश्वराय। आत्मा आत्मजाप्त गृहावित जनेषु सात्ते दुष्प्रपन्नाय गुणसंग विवर्जिताय नुक्तां विसहृदाय परिभविताय जन्मात्मने भगवते नमो ईश्वराय। यं धर्म काम अर्थ विमुक्ति काम भजने तु इष्टं गतिमपुप्नावति किं त्वदीस्तो रत्यापि देहमव्ययं करोतु मे अदेहृदयायो विमोक्षणम्। यं धर्माकम् अर्थ विमुक्ति काम भजन्त इष्टं गतिमाप्नुवन्ति किं त्वदासीशो रत्ययपि देहमव्ययं करोतु मे अधिभृन्द्य विमोक्षणम्। ह्यकन्ति नो यस्य नाकचन् धर्मवश्चन्ति ये वै भगवत्प्रपन्नाः अत्याभूतं तचिच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः। तमाश्रकं ब्रह्मपरं परेशं अव्यक्तं मध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवन्ति दूरम् अनन्तमद्यं परिपूर्णमीडे। यस्य ब्रह्मादय देवलोक शरच्चन्द्रनामरूप विविदीन पल्कव्यचाकलया कृता
यदार्चिषो अग्ने सवितुर्गभं वाष्टिजे देवन्ति संयन्त्य साकृत्स्वरिष्टो तन्दायत्ययं गुणसंप्रवाह बुद्धिर्मनकानि शरीरसर्गाः स वैन देवा असुरमर्त्यात्रियं ना स्त्री ना शंदो ना पुनम ना जंतु नायं गुणकर्म नासनच्चरच्चंद्र निषेदशेषो चयत्ता अशेषाः जी जी विशेनाहमिहामुय किं अन्तर्बाहिश्चवर्ता ये भयोन्याः इच्छामि कलेन यस्या विप्लवतस्य आत्मलोकवरण्यस्य मोक्षम् योगरन्दितकर्मणो हृदि योगविभति योग्निनोऽयं प्रपश्यन्ति योगश्यान्तं नतोऽस्म्यहम् नमो नमस्तुभ्यम् असयस्य वेदाशक्तितरयाय अखिलन्दिगुणयाः प्रपन्ना परया द्रुहन्ता शक्तय खदित्रियं नयं वप्यवात्मने नयं वेदास्वमान्तमनं यश्च यक्तः विद्यहस्तम् तं द्रुरायन्ति महत्यमं भगवन्तमितो अश्मयहम् चेतं त्यनेदं यः इदं स्वयं यस्मत् प्रश्याम च परस्थं प्रपद्ये स्वयं भुवम् ये स्वत्मनीदं निजमायाव अर्पितं क्वचित् विभातं क्वचित् तत्तिरोत्थितम् अविद्या दृक्साक्षयुभ्यं तदीक्षस्तयः आत्मा मूलो अवतु मां प्रपर्ते कालेन पञ्चत्वमेतेषु कृत्सानसौ लोकेषु बलेषु च सर्वहेतु तमस्तधा असिद्गहनं गभीरं यस्तस्य परेऽपि विर्जाति विभु नायस्य देवा ऋषया पदं विदुचन्तु पुनः को अर्हति गन्तुमीरितुं यदा न तस्य अकुरीतिभिविचष्टातो दुर्द्या अनुक्रमसामर्पातु यदा दृक्षोशवयस्य पदं सुमङ्गलं विमुक्त सङ्गामुनय सुसाधवा चरन्त्य लोकावृतमवारणं वने भूतनां भूताश्रित्सामेकतीः न विद्याते यस्य चाजन्म कर्म वा नानामरूपे गुणदोषाय वेव तदापि लोकाप्ययः सम्भव्यय सम्माव्यय तन्युन्कालमृच्छन्ति
తస్మై నమః పరేశాయ బ్రహ్మణే అనంత శక్తాయ అరూప్యో రూపాయ నమ ఆశ్చార్య కర్మణే నామాత్మ ప్రతిపాయ సాక్షినే పరమాత్మనే నమో గిరాం విదూరాయ మనసాక్షిస్తామపి నమాత్మా ప్రతిపాయ సాక్షినే పరమాత్మనే నమో గిరాం విదూరూప్య మనసాక్షిస్తం అపి సాత్వేన ప్రతిలభాయై నైష్కర్మయేన విపశ్చితాః నమా కైవల్యాన దయా నిర్వాణ శోక సంవిదేః సాత్వేన ప్రతిలభయాయ నైష్కర్మేయేన విపశ్చితేః నమా కైవల్యాన దయా నిర్వాణ శోక సంవిదేః నమసంతాయ ఘోరాయ ముదాయ గుణధర్మినేః నిర్విశేషాయ సంజ్ఞాయ నమో జ్ఞానగణయశ్చ నమస్తానాయ ఘోరాయ ముదాయ గుణధర్మినేః నిర్విశేషాయ సంజ్ఞాయ నమో జ్ఞానగణయశ్చ క్షేత్రగణాయ నమస్తుభ్యం సర్వత్యాక్షాయ సాక్షినే పురుషాయాత్మమూలాయ మూల ప్రకృత్యై నమః క్షేత్రజ్ఞాయ నమస్తుభ్యం సర్వత్యక్ష సాక్షినే పురుషాయాత్మమూలాయ మూల ప్రకృతాయ నమః సర్వేంద్రియే గుణదృష్టే సర్వప్రత్యాయ హేతవే హస్తాచ్ఛయాయుక్తాయ సదావసాయ తే నమః సర్వేంద్రయ గుణదృష్టే సర్వప్రత్యాయ హేతవే అసతాచ్ఛయాయుక్తాయ సదావసాయ తే నమః నమో నమస్తే అఖిలాకారణ్యాయ నిశకరణాయ అభూతకారణాయ సర్వాగమనాయ మహర్వాయ నమో అపర్వకాయ పరణాయ నమో నమస్తే అఖిలాకారణాయ నిష్కరణాయ అద్భుతకరణాయ సర్వగమామానయామహవాయ నమో అపర్వాగయ పరయాన్యయే గుణర్రణీచశ్చ చిదోక్షమాయ పాయ తత్క్షోభ విప్రూజతి మనసాయ నైష్కర్మ్యాభావేన వివర్జితాగమస్వయం పరాక్షయ నమస్కరోమి గుణరానిశ్చనాచిద్మూషణపాయ తక్షోభ విపుశ్చీత మనసాయ నైష్కర్మ్యాభావేన వివర్జితాగమస్వయం పరాక్షయ నమస్కరోమి మద్రుప్రపన్నాపశుపశు విమోక్షనాయ ముక్తాయ భూరి కారుణ్యాయ నమోలాయ స్వాంసేన సర్వతనుబృణ్మనసి ప్రాప్తీత ప్రజ్ఞాం దృశే భగవతే బృహతే నమస్తే మాతృప్రపన్నాపశుపశా విమోక్షనాయ ముక్తాయ భూరి కారుణ్య నమోనయాయ స్వాంసేన సర్వాతనుబృణ్మనసి ప్రతీత ప్రత్యగ్దృశే భగవతే బృహతే నమస్తే ఆత్మా ఆత్మ
प्राप्त गृह वित जनेषु सत्तै दुष्प्रपन्याय गुण संग विवर्जिताय नुक्तां भीष्महृदाय परिभविताय जनात्मने भगवते नमो ईश्वराय आत्मा आत्मजाप्त गृहावित जनेषु सात्तै दुष्प्रपन्नाय गुणसंघ विवर्जिताय नुक्तां भीष्महृदाय परिभविताय जन्मात्मने भगवते नमो ईश्वराय यम धर्म काम अर्थ विमुक्ति काम भजने तु इष्टं गतिमपुप्नावति किं त्वदीस्तो रत्यापि देहमव्ययं करोतु मे अदिप्रदयायो विमोक्षणम् यम धर्माकम् अर्थ विमुक्ति काम भजन्त इष्टं गतिमाप्नुवन्ति किं त्वदासीशो रत्ययपि देहमव्ययं करोतु मे अधिब्रन्द्य विमोक्षणम् यकन्ति नो यस्य नाकचन् धर्मवश्चन्ति ये वै भगवत्प्रपन्नाः अत्याभूतं तचिच्चरितं सुमंगलं गायन्त आनन्दसमुद्रमग्नाः तमाश्रकं ब्रह्मपरं परेशं अव्यक्तं मध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवन्ति दूरं अनन्तमत्यं परिपूर्णमीडे यस्य ब्रह्मादय देवलोक शरच्चन्द्रनामरूप विभीदीन पल्कव्यचाकलया कृता यदार्चिषो अग्निसवितुर्गभं वाष्टिजे निर्वन्ति संयन्त्य साकृत्स्वरिष्टो यत्ययं गुणसंप्रवाह बुद्धिर्मनकानि शरीरसर्गाः स वैन देवा असुरमर्त्यात्रियं नास्त्री नाशन्दो नापुनं नाजन्तो नायं गुणकर्मनाशनच्चरश्चन्द्रनिषेधशेषो च यत्ता अशेषाः जी जी विशेनाहमिहामुय किम् अन्तर्बाहिश्च वर्ताये भयोन्याः इच्छामि कलेन यस्या विप्लवतस्य आत्मलोकवरण्यस्य मोक्षम् योगरन्दितकर्मणो हृदि योगविभति योग्निनोऽयं प्रपश्यन्ति योगश्यान्तं नतोऽस्म्यहम् नमो नमस्तुभ्यम् असयस्य वेदाशक्तितरयाय अखिलन्दिगुणयाः प्रपन्ना परया द्रुहन्ता शक्तय खदीत्रियं नयं वप्यवात्मने नयं वेदास्वमान्तमनं यश्च यक्तहमित्यहस्तं तं द्रुरायन्ति महत्यमं भगवन्तमितो अश्मयहम् शांति शांति।